अखंडम सच्चिदानंदम अवांग मानसगोचरम आत्मानम अखिलाधारम आश्रय अभीष्ट सिद्धये। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। अत्यंतम खेदम अनुभवामि द्रवीभवति मे हृदयम् यत् यदा अहम् मम गुरुणां शास्त्रगुरुणां आचार्य एमएलएन मूर्ति महोदयानां आकस्मिक वियोगवार्तां श्रुतवान्। गतदिने सायं सार्धषड्वादने यदा अहम् सोशियल मीडिया मध्ये तत् वार्तां दृष्टवान् सपदि अहम् विश्वासमपि कर्तुं न शक्तः। अतः हठात् मया वेंकटेशमूर्ति महोदयेन सह संपर्क साधितः, ततः इमां दुःखदां वार्तां ज्ञात्वा अत्यंतं खेदम् अनुभवामि। अतः ते उत्तम शिक्षकः अत्युत्कृष्ट विद्वांसश्च आसन् अद्वैतवेदान्ते मीमांसाशास्त्रे न्यायशास्त्रे च। सकल सर्वदा सुमनस्काः भवन्ति, सहृदया भवन्ति सर्वेषां सर्वैश्च सह उत्तम संपर्कं संस्थाप्यते। क्रीडन्त इव जीवनं यापितवन्तः मम शास्त्रगुरवः, मम शोध कार्यस्य प्रथम मार्गदर्शकः मम ते, अहं तेषां प्रथम शोधछात्रः। पञ्चवर्षाणि यावत् महत्या प्रीत्या शास्त्राणि अध्याप्य मां योग्यं कारितवन्तः। अतः एतेषाम् अमर आत्मानां मम पूज्यगुरूणां कृते अहं सश्रद्धं हार्दिकीं श्रद्धाञ्जलिं विनिवेदयामि भगवते जगन्नाथाय यत् तस्य श्रीचरणयोः मम गुरुन् स्थानं प्रददातु इति। वस्तुतः तादृशः गुरवः कलौ दुर्लभा एव सन्ति, ये पितृस्नेहेन मातृस्नेहेन गुरुस्नेहेन विद्याम् अध्याप्य अद्य एतावत्पर्यन्तं माम् आनीतवन्तः, मां प्रापितवन्तः। अहम् आजीवनं जन्मनि जन्मान्तरे वा तेषाम् अधमन्यं भूत्वा एव तिष्ठामि, अधमन्नतामेव प्रकटयामि। अन्ते अमर आत्मनः तेषां सद्गतिं कामयमानः विरमामि विस्तरात्। ओम शांति शांति शांति।